सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणि नमोऽस्तुते। श्रीमद्देवी भागवतं प्रथमस्कन्धः प्रथमोऽध्यायः। ॐ श्रीचैतन्यरूपां तमाद्यां विद्यां च धीमहि बुद्धिं ज्ञानप्रचोदयात्। शौनक उवाच सूत महाभाग धन्योऽसि पुरुषर्षभ यदधीदा त्वया सम्यक् पुराणसंहिता शुभाः। अष्टादश पुराणानि कृष्णेन मुनिना नख कथितानि सुदिव्यानि पठितानि त्वया नख पञ्चलक्षणयुक्तानि सरहस्यानि मानद त्वया ज्ञातानि सर्वाणि व्यासा सत्यवती सुताद् अस्माकं पुण्ययोगेन प्राप्तस्त्वं क्षेत्रमुत्तमं दिव्यं विश्वसनं पुण्यं कलिदोषविवर्जितं समाजोऽयं मुनीनां हि श्रोतृकामोऽस्ति पुण्यदां पुराणसंहितां सुत प्रब्रूहि त्वं न समाहितः दीर्घायुर्भव सर्वज्ञ तावत्त्रयविवर्जितः कथयाद्य महाभाग पुराणं ब्रह्म संविदं श्रोत्रेन्द्रिययुतासूत नरास्वादविचक्षणाः न शृण्वन्ति पुराणानि वञ्चिता विधिना हि ते यदा जिह्वेन्द्रियाह्लादः षड्रसैः प्रतिपद्यते तदा श्रोत्रेन्द्रियाह्लादो वचोभिः स्मृतः अश्रोत्राफणिनः कामं मुह्यन्ति हि नभो गुणैः सकर्णायेन शृण्वन्ति तेऽप्यकर्णा कथं न च अध सर्वे द्विजा सौम्य श्रोतृकामा समाहिताः वर्तन्ते नैमिषारण्ये क्षेत्रे कलिभयार्दिताः येन केनाप्युपायेन कलातिवाहनं स्मृतं व्यसनैरिकमूर्खाणां बुद्धानां शास्त्रचिन्तनैः सात्विकं तत्र वेदान्तं मीमांसा राजसम्मतं तामसं न्यायशास्त्रं च हेतुवादाभियन्त्रितम् तथैव च पुराणानि त्रिगुणानि कदानकैः कथितानि त्वया सौम्य पञ्चलक्षणवन्ति च तत्र भागवतं पुण्यं पञ्चमं वेदसंविदं कथितं यत्त्वया पूर्वं सर्वलक्षणसंयुतम् उद्देशमात्रेण तदा कीर्तिदं परमाद्भुतं मुक्तिप्रदं मुमुक्षूणां कामदं धर्मदं तदा विस्तरेण तदा क्याहि पुराणोत्तममादरात् श्रोतुकामा द्विजा सर्वे दिव्यं भागवतं शुभं त्वं तु जानासि धर्मज्ञ पौराणीं संहितां किल कृष्णोक्तां गुरुभक्तत्वात् सम्यक् सत्त्वगुणाश्रयः श्रुतान्यन्यानि सर्वज्ञ त्वन्मुखानि स्त्राणि च नैव तृप्तिं व्रजामोद्य सुधापाने मरा यथा दिक्सुधां पिबदां सुध मुक्तिर्नैव कदाचन पिबन् भागवतं सद्यो नरो मुच्येद सङ्गडात् सुधापाननिमित्तं यत् कृता यज्ञासहस्रशः न शान्तिमधिगच्छामः सूद सर्वात्मना वयं मखानां हि फलं स्वर्गः स्वर्गात् प्रच्यवनं पुनः एव संसारचक्रेऽस्मिन् भ्रमणं च निरन्तरं विना ज्ञानेन सर्वज्ञ नैव मुक्ति कदाचन भ्रमदां कालचक्रेण नराणां त्रिगुणात्मके अध सर्वरसोपेतं पुण्यं भागवतं वद पावनं मुक्तिदं गुह्यं मुमुक्षूणां सदा प्रियम् इति श्रीदेवी भागवते प्रथमस्कन्धे प्रथमोऽध्यायः। सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणि नमोऽस्तुते। थैंक यू।